नमो नमः। वयम् आयुर्वेदः चिकित्साशास्त्रस्य छात्राः अस्य चलच्चित्रस्य साहाय्येन अस्माकं दिनचर्या प्रस्तुतं कुरुतम् इच्छामः। तदा आरभ्यताम्। अहम् अधुना 5 उत्तिष्ठामि। तदनन्तरं दन्तधावनं कृत्वा मुखप्रक्षालयामि। दन्तधावनं कृते आयुर्वेदशास्त्रे औषधिवनस्पतेः काष्ठस्य उपयोगं कुरुत्। वयं किञ्चित् कालं व्यायामं कृत्वा अहं मित्रे सह क्रीडाङ्गणे धावनं कृतवन्तः। तदनन्तरं वयं स्नानं कुरुत्। अधुना वयं विद्यालयं गत्वा पठितुं तत्परं भूत्वा गमिष्यामः। अधुना वयं विद्यालयं प्रति गच्छामः। एषः अस्माकं माननीय श्री अण्णासाहेब डांगे आयुर्वेद चिकित्सा महाविद्यालये अस्ति। तदनन्तरं सपाद 1वादनतः सपाद 2वादनपर्यन्तं व्याख्यानम् अस्ति। संहिताव्याख्याने अस्मान् विभिन्नवनस्पतेः विषये सूचना QR कोड् द्वारेण दीयते। एषः रचनाशरीरप्रत्याक्षिकम् अस्ति। रचनाशरीरप्रत्याक्षिके वयम् अस्थिशरीरं, सन्धिशरीरं, गर्भशरीरं तथा शवविच्छेदनं प्रक्रिया साहाय्येन पेशीनाम्, अस्थीनां तथा कोष्ठाङ्गस्य अध्ययनं कृतवन्तः। इदम् आमाशयमस्ति। इदं शोध्रान्त्र अस्ति। इदम् अस्माकं क्रियाशरीरस्य प्रात्यक्षिकम् अस्ति। अस्मिन् प्रात्यक्षिके वयम् अनेक व्यावहारिकपरीक्षणानि कुर्मः। अस्मिन् प्रात्यक्षिके रक्तपरीक्षणं, रक्तपेशीनां गणना इत्यादयः आधुनिक प्रात्यक्षिकानि कृतवन्तः। तथा सार्तापरीक्षणं, प्रकृतिपरीक्षणं, वृद्धिक्षयपरीक्षणम् इत्यादयः आयुर्वेद प्रात्यक्षिकानि कृतवन्तः। आयुर्वेद प्रात्यक्षिकानि कृत्वा वयं श्लोकानि पाठान्तरं कुर्मः। महाविद्यालयस्य अनन्तरं वयं रुग्णालयं गच्छामः। एवः अस्माकं पञ्चकर्मविभागः अस्ति। अत्र स्नेहनं, स्वेदनं, विरेचनं, वमनम् इत्यादयः विभागाः सन्ति। एते ये लोकाः सन्ति, एषः उपयोगः रक्तमोक्षणार्थं भवति। महाविद्यालयस्य पश्चात् वयम् अध्ययनार्थं ग्रन्थालये अध्ययनकक्षे गच्छामः। वयं सर्वे सन्दर्भपुस्तकानि गृहीत्वा अध्ययनकक्षे एकत्र अध्यापनं कुर्मः।
समूहाध्ययनं कृत्वा वयं विषयस्य उत्तमं ज्ञानं प्राप्नुमः तथा सर्वेषां शङ्कायां निवारणं भवन्ति च। अध्ययनकक्षात् बहिः भोजनालयं गत्वा वयं भोजनं कुर्मः। इदं भोजनं षडरसयुक्तं बहु स्वादु तथा पौष्टिकम् अस्ति। अस्मिन् पात्रे ओदनं, रोटिका, रसं, शाकं सन्ति। वयं भोजनं कृत्वा किञ्चित् कालं मनोरञ्जनं कृत्वा निद्रां गच्छामः।